नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं दशमः सर्गः। राज्यनिर्वासकथनं। ततः क्रोधसमाविष्टं संरब्धं तमुपागतम् अहं प्रसादयाञ्चक्रे भ्रातरं हितकाम्यया। दिष्ट्यासि कुशली प्राप्तः दिष्ट्यापि निहतो रिपुः। अनाथस्य हि मे नाथः त्वमेको नाथनन्दनः। इदं बहुशलाकं ते पूर्णचन्द्रमिवोदितं छत्रं सवालव्यजनं प्रतीचस्वमयोद्यतम्। आर्तच्चादबिलद्वारि स्थितः संवत्सरं नृप। दृष्ट्वाहं शोणितं द्वारि बिलाच्चाभिसमुत्थितं। शोकसंविघ्नहृदयः वृषं व्याकुलितेन्द्रियः। अभिधाय बिलद्वारं गिरिशृङ्गेन तत्तदा। तस्माद्देशादपाक्रम्य किष्किन्धां प्राविशं पुनः। विषादाद्विहमां दृष्ट्वा पौरैर्मन्त्रिभिरेव च अभिषिक्तो न कामेन तन्मे त्वं क्षन्तुमर्हसि। त्वमेव राजा मानार्हः सदा चाहं यथा पुरं। राजभावनियोगोऽयं मया त्वद्विरहात् कृतः। सामात्यपौरनगरं स्थितं निहतकण्टकं। न्यासभूतमिदं राज्यं तव निर्यातयाम्यहं। मा च रोषं कृता सौम्य मयि शत्रुनिबर्हण। याचे त्वां शिरसा राजन् मया बद्धोऽयमञ्जलिः। बलादस्मि समागम्य मन्त्रिभिः पुरवासिभिः। राजभावे नियुक्तोऽहं शून्यते शजिकीषया। स्निग्धमेवं ब्रुवाणं मां स तु निर्भक्ष्य वानरः। दिक्त्वामिति च मामुक्त्वा बहुतत्तदुवाचः। प्रकृति च समानीय मन्त्रिणश्चैव सम्मतान्। मामाह सुहृदां मध्ये वाक्यं परमगर्हितं। विदितं वो यथा रात्रौ मायावी स महासुरः। मां समाह्वयतः क्रूरः युद्धकाङ्क्षी सुदुर्मतिः। तस्य तद्गर्जितं श्रुत्वा निःसृतोऽहं नृपालयात्। अनुयातश्च मां तूर्णम् अयं भ्राता सुदारुणः। स तु दृष्ट्वैव मां रात्रौ सद्वितीयं महाबलः। भ्रातृवद्भयसन्त्रस्तः वीक्ष्यावां तमनुद्धृतौ। अनुद्धृतश्च वेगेन प्रविवेश महाबिलं। तं प्रविष्टं विदित्वा तु सुघोरं सुमहद्बिलम्। अयमुक्तोत मे भ्राता मया तु क्रूरदर्शनः। अहत्वा नास्ति मे शक्तिः प्रतिगन्तुमितः पुरीं। बिलद्वारि प्रतीक्षत्वं यावदेनं निहन्यहम्। स्थितोऽयमिति मत्वा तु प्रविष्टोऽहं दुरासदं। तं च मे मार्गमाणस्य गतः संवत्सरस्तदा। स तु दृष्टो मया शत्रुः अनिर्वेदाद् भयावहः। निहतश्च मया तत्र सोऽसुरो बन्धुभिः सह। तस्यास्यात् प्रवृत्तेन रुधिरौघेन तद्बिलं। पूर्णमासी दुराक्रामं स्तनतस्तस्य भूतले। सूदयित्वा तु तं शत्रुं विक्रान्तं दुन्दुभे सुतं। निष्क्रामन्नेव पश्यामि बिलस्यापि हितं मुखं। विक्रोशमानस्य तु मे सुग्रीवेति पुनः पुनः। यदा प्रतिवचो नास्ति ततोऽहं वृषदुःखितः। पादप्रहारैस्तु मया बहुभिस्तद्विदारितं। ततोऽहं तेन निष्क्रम्य पदापुरमुपागतः। अत्रानेनास्मि समृद्धः राज्यं प्रार्थयतात्मनः। सुग्रीवेन नृशंसेन विस्मृत्य भ्रातृसौहृदं एवमुक्त्वा तु मां तत्र
वस्त्रेणैकेन वानरः तदा निर्वासयामास बाली विगतसाध्वसः तेनाहमपविद्धश्च कृतदारश्च राघव तद्भयाच्च महीकृष्णा क्रान्तेयं सवनार्णवं ऋष्यमूकं गिरिवरं भार्याहरणदुःखितः प्रविष्टोऽस्मि दुरादर्शं बालिनः कारणान्तरे एतत्ते सर्वमाख्यातं वैरानुकदनं महत् अनागसा मया प्राप्तं व्यसनं पश्य राघव बालिनस्तु भयार्तस्य सर्वलोकभयङ्कर कर्तुमर्हसि मे वीर प्रसादं तस्य निग्रहात् एवमुक्तस्तु तेजस्वी धर्मज्ञो धर्मसंहितं वचनं वक्तुमारेभे सुग्रीवं प्रहसन्निव अमोघा सूर्यसङ्काशाः ममैते निशिता शराः तस्मिन् बालिनि दुर्वृत्ते निपतिष्यन्ति वेगिताः यावत्तं नाभिपश्यामि तव भार्यापहारिणं तावत् स जीवेत् पापात्मा बाली चारित्रदूषकः आत्मानं मानात् पश्यामि मग्नं त्वां शोकसागरे त्वामहं तारयिष्यामि कामं प्राप्स्यसि पुष्कलं तस्य तद्वचनं श्रुत्वा राघवस्यात्मनो हितं सुग्रीवः परमप्रीतः सुमहद्वाक्यमब्रवीत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे राज्यनिर्वासकथनं नाम दशमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।